ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्म आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये च नमः परमात्मने। तो अहं फलकं दर्शयामि। यदि कुत्रचित् मम ध्वनिविच्छेदः स्यात् तर्हि अवश्यं सूचयन्तु, यतः अहं ग्रामे अस्मि। अद्य अत्र वृष्टिः अपि महती अस्ति। आरम्भे एव किमपि न श्रुतवती आसम्। एवमेव अधुना तु इदानीं श्रूयते। हा, श्रूयते महोदय, सम्यक् श्रूयते। ग्रामे वृष्टिः महती अस्ति। कदाचित् मध्ये मध्ये नेट्वर्क् गच्छेत् इत्यपि भवेत्, अतः श्रूयन् वदन्तु तत्क्षणं यदा न श्रूयेत। अपि च स्क्रीन् शेर् सद्यः कृतवान् अस्मि। यदि कष्टं भवति तदा स्क्रीन् अद्य शेर् नापि कुर्याम्, यतः स्क्रीन् शेर् मध्ये तर्हि अधिकम् ऊर्जां स्वीकरोति यन्त्रम् अन्तर्जालस्य। अस्तु, समीचीनम्। गते पाठे वयं यद्यत् पठितवन्तः तत् एकवारं स्मरामः। अस्माकं क्रमे स्वर्गवर्गस्य अमरकोशस्य प्रथमकाण्डस्य प्रथमस्य स्वर्गवर्गस्य षड्विंशः पाठः गतपाठः प्रवृत्तः। तत्र अनिरुद्धस्य कृष्णस्य पौत्रस्य नामद्वयम् अस्माभिः द्वे नामद्वयं पठितम्। अनिरुद्धः उषापतिः इति नामसंज्ञाद्वयम्। प्रसिद्धा संज्ञा तु अनिरुद्धः इत्येव भवति। विशेषणभूता संज्ञा उषापतिः इति भवति। संज्ञा द्विधा भवन्ति। प्रसिद्धा नाम तस्य मूलतः यत् प्रसिद्धं नाम भवति तत्, पुनः प्रसङ्गानुरोधेन विशेषणकोटौ प्रविशन्ति याः संज्ञाः ताः संज्ञाः अपि भवन्ति। आम्, ततः लक्ष्म्याः षट् नामानि पठितानि। लक्ष्मीः पदमालया पद्मा कमला श्रीर्हरिप्रिया इति। एकं विष्णुशङ्खस्य शङ्खो लक्ष्मीपतेः पाञ्चजन्यः। एकं विष्णुचक्रस्य चक्रं सुदर्शनः। एकं विष्णुगदायाः कौमोदकी गदा। एकं विष्णुखड्गस्य खड्गो नन्दकः। एकं विष्णुमणेः कौस्तुभो मणिः इति। तत्र आम्, सार्धद्विश्लोकभागेन अस्माभिः एतावन्तः विषयाः पठिताः। षड्विंशः एषः पाठः आसीत्। अधुना अस्माकं क्रमे स्वर्गवर्गस्य सप्तविंशः पाठः आरब्धः भवति। आ, तत्र नवगरुडस्य नाम नवनामानि गरुडस्य अस्माभिः पठनीयानि। कश्चन प्रसिद्धः पक्षिविशेषः यस्य नवनामानि पठ्यन्ते। एकवारं श्लोकम् उच्चारयामि। गरुर्मान् जातमस्ति, अत्र मया किञ्चित् करेक्षन् करणीयम्। गरुत्मान्, गरुत्मान् इति अस्ति। गरुत्मान् गरुडस्तार्क्ष्यो वैनतेयः खगेश्वरः नागान्तको विष्णुरथः। अत्रापि किञ्चित् लेखने दोषः जातः अस्ति। विष्णुरथः सुपर्णः पन्नगाशनः इति। अस्मिन् श्लोके गरुडस्य नवनामानि सन्ति। तर्हि पश्यामः। इमानि यानि नव नवसङ्ख्याकानि नामानि वर्तन्ते, तेषां व्युत्पत्तिलभ्यः अर्थः कः, कथम् इमानि व्युत्पद्यन्ते इति। तत्र आम्, गरुत्मान् इति प्रथमा आख्या दृश्यते। समीचीनम्। गरुतः, गरुतौ गरुतः एवं रूपाणि भवन्ति। तर्हि पश्यन्तु, बहुवचने नाम प्रथमाविभक्ते बहुवचने एतद् रूपं भवति किं, गरुतः इति।
तत्र गरुतः अर्थात् पक्षाः मीन् विंग्स् इति वदामः खलु, आङ्ग्ले इति स्मरामि, पंख हिंदी में बोलते हैं, सन्ति अस्य इति अर्थे गरुत् इति शब्दात् तत्र मतुप् प्रत्ययः भवति। तदस्यास्त्यस्मिन् इति मतुपु इति अस्ति खलु, प्रसिद्धः मतुबर्थः। तत् अस्य अस्ति, तत् अस्मिन् च अस्ति इति अर्थद्वयं भवति। उभयथापि अर्थसङ्गतिः भवति। तर्हि गरुत् मतुप्, मतुपः मत् अवशिष्यते, गरुत् मत्। हम्म? इदानीं गरुत् मत् इति स्थिते झयः इति सूत्रेण, गरुत् इति शब्दः झयन्तः भवति, अतः झय इति सूत्रेण गरुत् इत्येतस्य तकारस्य स्थाने दकारादेशः प्राप्यमाणः भवति। परन्तु तस्य निषेधः क्रियते। एकं सूत्रमस्ति, मादुपधायाश्च मतोर्वो यवादिभ्यः, अयवादिभ्यः नाम यवादिगणे ये पठिताः सन्ति शब्दाः। एकक्षणं मया किञ्चित् असङ्गतमुक्तं, पुनः वदामि। एकक्षणं, किम् असङ्गतमुक्तं मया? हा, झयः इत्यनेन गरुत् इत्यत्र तकारस्य दकारः उक्तः, तथा न झयः इत्यनेन झयन्तात् परस्य मतुप् इत्यस्य मकारस्य वकारादेशः भवति इति उच्यते। अतः पूर्वं मया या पङ्क्तिः उक्ता तां परिष्कुर्वन्तु। हा, तर्हि यदि झयः इत्यनेन सूत्रेण गरुत् मत् इति स्थिते मत् इत्यत्र विद्यमानस्य मकारस्य वकारादेशः स्यात्, तर्हि तु गरुत् वत् इति स्यात्। अनिष्टं रूपं स्यात्। वकारः तु नापेक्षितः, मकारः एव अपेक्षितः, एवं खलु। अतः प्रकृते मादुपधायाश्च मतोर्वो यवादिभ्यः, अदुपधायाः च मतोः वः अयवादिभ्यः इति तत्र उच्यते। नाम न यवादिभ्यः, अयवादिभ्यः, नाम तत्र गरुत् इति शब्दः अ, अ, यवादिगणे अन्तर्भाव्यते इति कारणतः तत्र यवादिगणे ये शब्दाः पठिताः सन्ति तेभ्यः शब्देभ्यः परतः विद्यमानस्य मतुपः मकारस्य वकारादेशः यः प्राप्तः भवति तस्य निषेधः उच्यते। अतः मतुप् इत्यत्र वर्तमानस्य अथवा विद्यमानस्य मकारस्य वकारादेशः न भवति। अतः एतत् गरुत् वत् गरुत् मत्, मकारः तथैव तिष्ठति, अतः गरुत् मत् इति रूपं सिद्धं भवति। ततः यथा पुल्लिङ्गे रूपाणि भवन्ति, पुल्लिङ्गे एव भवन्ति, गरुत्मान्, गरुत्मन्तौ, गरुत्मन्तः इत्यादीनि रूपाणि अत्र जायन्ते। एषः महोदय, अत्र हा, तकारस्य दकारः किमर्थं न अभवत्? अपि च दकारस्य नकारः अपि भवितुम् अर्हति खलु? हा, अत्र प्रत्यये भाषायां नित्यं। हा हा अते मतु यचिभम् एतत् सूत्रानन्तरं किं सूत्रमस्ति अष्टाध्याय्यां पश्यन्तु। अहं वो सूत्र मेरी पदान्तकार्यमस्ति न, गरुत् इति न पदान्तकार्यम् अस्ति। न पदान्तत्वमस्ति। न न पदान्तत्वं मतु प्रत्ययः मात्र यचिभम् एतत् प्रत्यये सूत्रानन्तरम् एकं सूत्रमस्ति, पश्यन्तु भवति मम। चेत्, प्रत्ययः भवति चेत् नित्यं भवति खलु? आ अत्र आ, पश्यन्तु, अत्र पश्यन्तु, एतत् सूत्रं पश्यन्तः सन्ति। यचिभम् अनन्तरं किं सूत्रमस्ति यद् मया दर्श्यमानमस्ति? हरिः ओम्, एम् ऐ ऑडिबल? ह्रस्वौ मत्वर्थे। इनच्। न न न न। यच् आम् महोदय, तसौ हा, मत्वर्थे। तसौ मत्वर्थे इति अस्ति। अस्य सूत्रार्थं पश्यन्तु। तकारान्तं सकारान्तं शब्दरूपं मत्वर्थे प्रत्यये परतः भसौन्यं भवति। अत्र अस्ति महोदयायाः प्रश्नस्य समाधानम्। अस्तु, इदानीं
अस्य प्रश्नस्य उत्तरं प्राप्तुं भवद्भिः द्वित्राः विषयाः अवधानेन श्रोतव्याः। गरुत्मान् हा गरुत्मान् इत्यत्र अस्माभिः मतुप् प्रत्ययः कृतः। मतुप् तद्धितप्रत्ययः भवति। कस्मिन् अर्थे कृतः? गरुतः अस्य अस्य वर्तन्ते अथवा गरुतः अस्मिन् सन्ति। तद्धितप्रत्ययः सुबन्तात् भवति। तद्धितेषु कश्चन भागः, नाम केचन तद्धितप्रत्ययाः सुबन्तेभ्यः भवन्ति, केचन च तद्धितप्रत्ययाः सुबन्तेभ्यः न प्रातिपदिकेभ्यः भवन्ति। सः विषयः तद्धितप्रकरणे विस्तरेण चर्च्यते। अस्तु, तर्हि अत्रापि समासवत् विग्रहपरम्परा भवति। तद्धितेषु वदामि, गरुतः अस्मिन् सन्ति इति लौकिकविग्रहः भवति। अलौकिकविग्रहः कः भवति तर्हि? गरुत् जस्, सम्यक्। मतुप् इति अलौकिकविग्रहः भवति। मतुप् तद्धितान्तः अतः गरुत् जस् मतुप् इति एतावतः मतुबन्तस्य समुदायस्य कृतद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा भवति। तदनन्तरं सुपोधातु प्रातिपदिकयोः इति सूत्रेण जस् इति विभक्तेः लुक् भवति। तर्हि तत्र मरुत् मतुप् मरुत् मत् इति स्थिते प्रत्ययलक्षणं समाश्रित्य तत्र मरुत् एतस्य सुबन्तत्वं जायते। सुबन्तत्वं जायते चेत् सुबन्तत्वात् पदत्वमपि जायते। पदत्वं यदि स्यात् तर्हि जष्ट्वं स्यात्, अथवा पदत्वाश्रितानि कार्याणि यानि यानि सन्ति सन्धिकार्याणि तानि अत्र प्राप्तानि स्युः, अनुनासिकादीनि अन्यानि च। परन्तु अत्र प्रत्ययलक्षणं भवति चेदपि पदसंज्ञायाः बाधः क्रियते भसंज्ञया। केन सूत्रेण? तसौ मत्वर्थे इत्यनेन। सूत्रस्य अर्थं पश्यन्तु। तकारान्तं सकारान्तं शब्दरूपं मत्वर्थे प्रत्यये परतः भसंज्ञं भवति। अतः प्रकृते एकक्षणं मान्यः। नमस्ते जी। जी, अहं प्राप्तः तद्दिने रात्रौ 10:30 मम काचित् कक्षा चलति, समाप्य करोमि। अस्तु, करोमि। हा, श्रूयते खलु मान्याः? विजयाजी, लक्ष्मी, आम् आं महोदय, वंशीजी। आम् अस्तु अस्तु, आं श्रूयते। क्षन्तव्यः। तर्हि प्रकृतम् आगच्छामि। तर्हि मरुत् गरुत् मत् इति स्थिते मरुत् इत्यत्र यः तकारः तस्य नाम तकारान्तस्य भसंज्ञा भवति। भसंज्ञा यदि भवति तदा पदसंज्ञाश्रितं यत्किमपि कार्यं न भवति। अतः गरुत् इत्यत्र विद्यमानः तकारः तथैव तिष्ठति। अतः मरुत्वत् इत्येव भवति। तत्र वत्वानन्तरं जष्ट्वकार्यं न भवति। मरुद्वत् इति न भवति। इति पाणिनेः तसौ मत्वर्थे इति उदाहरणम् इति सूत्रम्, अपि च उदश्वित्वान् विद्युत्वान् यशस्वी पयस्वी कौमुद्यामपि पश्यामः किमुदा विदुष्मान् इमानि उदाहरणानि तत्र द्रष्टुं शक्यन्ते। तर्हि महोदय, भवत्याः जिज्ञासायाः समाधानं लब्धं किम्? विजय महोदय? आं महोदय। तर्हि अग्रे गच्छामः। वंशीजी, भवती अपि किमपि वदति स्म? न न अवबुद्धं महोदय। अस्तु, तर्हि उत्तमम्। अग्रे गच्छामः। तर्हि
गरुत्मान् इति तु सिद्धं नाम गरुत्मत् इति शब्दः यदा सिद्धः भवति तदा विभक्तिकार्यं भवति सुप्रत्ययः आगच्छति उपधा दीर्घः भवति यदा भवान् महान् इत्यादीनि रूपाणि सिद्ध्यन्ति तद्वत् गरुत्मान् इति रूपं सिद्धं भवति अ, गरुत् शब्दस्य व्युत्पत्तिः अपि यद्यपि मूलतः मूले यदा गरुत् शब्दः पृथक्तया पठिष्यते तदा चर्चिष्यते परन्तु सामान्यतया अत्रापि गरुत् शब्दस्यापि प्रकृतिप्रत्ययचर्चां वयं कुर्मः घृ धातुः शब्दार्थकः भवति तर्हि गृणाति अर्थात् शब्दायते वायुवेगेन यः सः गरुत् भवति पुल्लिङ्गे एषः शब्दः यदा कश्चन पक्षी डयनं करोति तदा वायुवेगेन तस्य पक्षाभ्यां सह यदा स्पर्शः जायते तदा कश्चन शब्दः उत्पद्यते एवं खलु अतः तादृशव्युत्पत्तिं पुरस्कृत्य औणादिकमेकं सूत्रं मृग्रोर्तिः तेन गृ धातोः उति प्रत्ययः क्रियते उति एतस्य उत् अवशिष्यते गृ उत् ऋकारस्य गुणः भवति गर उत् गरुत् इति शब्दः सिद्धः भवति सम्यक् एतत् गरुत्मान् शब्दविषये विशेषः उक्तः एषः विशेषः उक्तः अग्रे गरुडः इति अस्ति द्वितीयं नाम तस्य व्युत्पत्तिं पश्यामः पश्यन्तु गरुद्भिर्डयते इति नाम पक्षैः डयनं करोति यः सः गरुडः भवति तर्हि भवन्तः अत्र पश्यन्तु डीङ् विहाय सा गतु अस्य धातुः डी इति अवशिष्यते नाम डयते इत्यत्र डीङ् इति धातुः भवति तस्य डी अवशिष्यते तर्हि गरुति इति उपपदे सति अन्येभ्योऽपि अन्येभ्योऽपि दृश्यते इति वार्तिकेन दप् प्रत्ययः भवति एतद् वार्तिकं भवन्तः अस्मिन् सूत्रे द्रष्टुं शक्नुवन्ति गत्वा भाष्ये आम् तर्हि डप् प्रत्ययः भवति का स्थितिः जायते गरुत् डी द पुनः वदामि गरुत् डी द इति स्थिते ततः अत्र गरुत् इत्येतस्य यः तकारः अस्ति खलु तस्य लोपः पृषोदरादित्वात् अर्थात् एकं सूत्रं वर्तते पृषोदरादीनि यथोपदिष्टम् पाणिनि महोदयेन एकः गणः कृतः अस्ति पृषोदरादिगणः तस्मिन् गणे सः अस्माकं कृते ये शब्दाः सन्ति तेषां शब्दानां साधनाय पाणिनिमहोदयः अस्माकं कृते स्वातन्त्र्यं दत्तवान् अस्ति खुली छूट दी है उन्होंने किं स्वातन्त्र्यं भवन्तः शिष्टानां ये प्रयोगाः सन्ति ते प्रयोगाः यदि मम अष्टाध्याय्यां विद्यमानेन सूत्रेण न सिद्ध्यन्ति तर्हि भवन्तः तान् प्रयोगान् साधयितुं व्याकरणदृष्ट्या साधयितुं यत् कर्तुम् इच्छन्ति तत् कुर्वन्तु स्वतन्त्रता अस्ति भवतः यथा प्रकृते गरुत् इति शब्दस्य तकारस्य लोपः न केनापि सूत्रेण प्राप्यमाणः अस्ति एवं खलु समग्र अष्टाध्याय्यां केनापि सूत्रेण तकारलोपः न प्राप्यमाणः अस्ति अतः तत्र उच्यते पृषोदरादित्वात् तलोपः मतलब कि इस शब्द को उठा करके पृषोदरादिगण में रख दें और बस हो गया काम वहां जा करके वो ऑटोमेटिकली ही जो चाहिए वैसा हमसे करवा देता है अर्थात यथा व्यवस्था अस्माकं कृते अपेक्षिता सा व्यवस्था अत्र उपलब्धा भवति अतः तकारस्य लोपं कुर्मः एवं बहवः उपायाः क्रियन्ते अस्माभिः वैयाकरणैः तत्र महाभाष्यकारः स्वयं सूत्रकारः प्रमाणम् अस्ति महाभाष्यकारः स्वयं कथयति शिष्टाः खलु यत्र प्रमाणं किमष्टाध्याय्यात् तत्र क्रियते शिष्ट प्रयोग जहां पर प्रमाण है तो वहां पर अष्टाध्यायी के द्वारा भला क्या किया जाए अर्थात अष्टाध्यायी भी शिष्ट प्रयोगों का निबंधन नहीं कर सकती अथवा शिष्ट प्रयोगों से बढ़कर के अष्टाध्यायी नहीं है
तस्य च अयं नाभिप्रायः यत् अष्टाध्यायी तुच्छः अस्ति, परन्तु सः अर्थात सूत्रकार भगवान पाणिनि जी ने, वार्तिककार भगवान वररुचि ने, भाष्यकार भगवान पतंजलि जी ने मुनित्रयस्य यः समुदायः अस्ति, तस्मात् मुनित्रयात् प्राक्तनाः ये शिष्टाः सन्ति, प्राक्तनाः वा परवर्तिनः वा, तेषां कृते महान् कश्चन आदरः दत्तः अस्ति। तादृशः प्रयोगः यद्यपि विरलाः, अन्यथा यद्यपि त्रिमुनिव्याकरणेन यस्य शब्दस्य व्यवस्था न कृता स्यात्, तादृशं शब्दं वयं न पश्यामः लोके, सर्वमपि अत्र व्युत्पाद्यते। अस्तु, तर्हि मन्ये गरुडः, ड ड इति प्रत्ययः यः अस्ति तस्य यथावत् रूपं स्वीक्रियते, डकारः तथैव स्वीक्रियते। एषः कृत् प्रत्ययः भवति ड, यतः तृतीयाध्यायप्रसङ्गश्चेत् कृत् प्रत्ययः अस्ति, यतः डि धातोः एषः प्रत्ययः विहितः। किञ्चित् अवशिष्यते खलु रूपसिद्धिः, अवशिष्यते। का स्थितिः आसीत् आरम्भे? गरुत् डीड इति खलु मया स्थितिः उक्ता। तलोपस्य आं उपायः, महोदय। तलोपस्य उपायः उक्तः, अन्येभ्यो दृश्यते इति वार्तिकेन। इदं डप् प्रत्ययस्य डकारस्य इतसंज्ञा भवति चुटु इत्यनेन, गरुत् डी अ इति स्थितिः जाता। ततः टेः इति सूत्रेण डी इत्यत्र विद्यमानस्य टेः अर्थात् ईकारस्य लोपः भवति। गरुत् ड अ, क्षम्यतां, गरु ड अ, गरुड इति स्थितिः जायते। अतः गरुडः विभक्तिकार्ये कृते गरुडः इति प्रयोगः सिद्धः भवति। मन्ये स्पष्टः स्याद्विषयः। कोऽपि प्रश्नश्चेत् प्रष्टुं शक्यः, अन्यथा पाठान्ते अपि चर्चा भवितुमर्हति। महोदय अग्रे क्षम्यताम्। अनन्या तत्र ड प्रत्ययः भवति किल तत्र आम् वार्तिकेन, आम्। तस्मात् पूर्वं डि अपि भवति किल, डी गरुत् तु डीडः धातुः इति अस्ति, भवति। डी धातुः अस्ति। ओ ढी धातुतः, ओके। डीङ् विहाय ढी सा धातु गतौ, डीङ् एवम् विहाय सा अस्तु, गतौ इति अस्ति खलु टीकायां लिखितः। सत्यं सत्यम्, आम्, ओके क्षम्यताम्, अस्तु अवगतम्। सः धातुः भवति। हा, अग्रिमं नाम वर्तते तार्क्ष्यः इति। तर्हि अत्र व्याख्याता कथयति, किं कथयति पश्यन्तु। तार्क्ष्यस्य अर्थात् कश्यपस्य अपत्यम्, ऋष्यण नाम ऋष्यन्धकवृष्णिकुरुभ्यश्च, अत्र तेन सूत्रेण ऋष्यन्धकवृष्णिकुरुभ्यश्च तेन सूत्रेण अण् प्रत्ययः भवति। कश्चन अस्ति तार्क्ष्यः, तस्य अपत्यम् इति अर्थे अण् प्रत्ययः, तार्क्ष्य अण्, अणः अवशिष्यते। तार्क्ष्य इत्यत्र यस्य इत्यनेन अकारस्य लोपः भवति, अन्ततः तार्क्ष्य इत्येव आगच्छति। वस्तुतः अत्र तार्क्ष्यस्य अपत्यं, तार्क्ष्य अर्थात् काश्यपः, तस्य अपत्यम् इति साक्षात् न युज्यते। तक्षकः अस्ति न, तक्षकः मुनेः अपत्यम् अस्ति। न न, अत्र वस्तु तार्क्ष इति तृक्ष इति पश्यन्तु, अपरा व्युत्पत्तिः अस्ति खलु, सा युज्यते अत्र पश्यन्तु। तृक्षस्य अपत्यं गर्गादित्वात्, ञै अर्थात् गर्गादिभ्यो ञै इति अस्ति। तृक्ष तत्र कश्चन वर्तते, काश्यपस्य एव नाम तृक्ष इति, अथवा काश्यपस्यपि पितुः नाम तृक्ष इति तद्द्रष्टव्यम्। वस्तुतः गर्गादिभ्यो यञ् इत्यनेन यः यञ् उच्यते खलु, सः गोत्रापत्यार्थे भवति। भवतां यदि तद्धितस्य किञ्चित् अध्ययनमस्ति तर्हि गोत्रापत्यं किं भवति? पौत्रादारभ्य या वंशपरम्परा भवति, सा वंशपरम्परा गोत्रापत्ये अन्तर्भवति। प्रपौत्रादारभ्य या वंशपरम्परा भवति, नाम प्रपौत्रोऽपि तत्र अन्तर्भवति।
तस्याः वंशपरम्परायाः पाणिनीयशास्त्रे युवसंज्ञा भवति। अपत्यं पौत्रप्रभृतिगोत्रं जीवति तु वंशे युवा वान्यस्मिन् सपण्डे स्थविरतरे जीवति इत्यादीनि सूत्राणि तत्र तद्धितेषु भवन्ति। अतः अत्र तृक्षस्य गोत्रापत्यम् तृक्षस्य अपत्यम् इत्यर्थे आदौ तार्क्षशब्दः साधनीयः। तार्क्ष किं तार्क्ष इति। तर्हि तार्क्ष तृक्ष एतस्मात् ऋष्यणी कृते नाम ऋष्यन्ते वृष्णीगृभ्यश्च इत्यनेन अण् भवति। तृक्ष अण् आदिवृद्धिः तार्क्ष अलोपः तार्क्ष तार्क्ष इति रूपं सिद्धं भवति। तृक्षस्य गोत्रापत्यम् अर्थे इत्यर्थे गर्गादिभ्यो इत्यनेन यञ् वक्तव्यः इति मम मतिः। अत्र कश्चन लेखनदोषः जातः वर्तते वा इति भाति मम। कुत्र? अत्र पश्यन्तु तार्क्ष्य इत्यत्र एकक्षणं डिलैन् गलत् फलत् लग गई। अस्तु तार्क्ष्य इत्यत्र अत्र साक्षात् अत्र तार्क्षस्य नाम तार्क्ष इति अकारान्त यकारः नास्ति तत्र। अतः किं करणीयम् अत्र तृक्षशब्दः यः अस्ति खलु तस्मात् गोत्रापत्यार्थे यञ् प्रत्ययः करणीयः एतद् युज्यते। अर्थात तृक्ष का पुत्र तार्क्ष और तृक्ष का जो गोत्रापत्य है अर्थात तृक्षस्य अपत्यस्य अपत्यं यः वर्तते सः कः तार्क्ष्यः। तर्हि अत्र तृक्ष शब्दात् गर्गादिभ्यो यञ् इत्यनेन यञ् प्रत्ययः करणीयः। तृक्ष यञ् यञः य आदिवृद्धिः तद्धितेषु चामादित्यनेन ऋवर्णस्य स्थाने आर् तार्क्ष य यस्य इति च तार्क्ष् य तार्क्ष्या इति रूपं सिद्धं भवति। अतः प्रथमतया व्युत्पत्तिं यद् आरब्धवान् खलु तार्क्ष्य इति कृत्वा तत्र अहं किञ्चित् सन्देहमि अर्थात् सन्देहं करोमि अत्र तथा न लेखनीयमासीत् इति भाति मम। अस्तु भवतां प्रश्नः यदि स्युः पश्चात् चिन्तनं कुर्मः। सद्यः भवन्तः एतां व्युत्पत्तिं स्वीकुर्वन्तु। तृक्षस्य अपत्यं गर्गादिभ्यो इत्यनेन यञ् यकारोऽपि सुलभः सर्वं भवति अतः एतत् स्वीकुर्वन्तु। अत्रापि स्यात् किमपि परन्तु तार्क्ष्य शब्दः तु आदौ एव सिद्धः अस्ति खलु गोत्रापत्यार्थे। तर्हि तार्क्ष्यस्य अपत्यम् इत्यनेन यदि अण् कृतः एकक्षणम् एकं सूत्रमस्ति किम् यकारलोपं करोति अनादि कुत्र आगच्छति एकक्षणम् एकक्षणम् अनादि आगच्छति अपत्य आपत्यस्य च तद्धितेनाति एतत् किं वदति एकवारं पश्यामः स्मृतं मया। आपत्य यकारस्य हलः उत्तरस्य तद्धिते अनाकारः सम्यक् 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 सम्यगेव उक्तवान् तर्हि सः मम ज्ञानोदयः अधुना जातः। स्मृतं समयेन स्मृतम् अतः आगतं बुद्धः। तार्क्ष्यस्य अपत्यमिति यदि कथयामः तर्हि तद्धितस्य च किं किं सूत्रमुक्तमग्ने मया क्षणमेकम् आपत्यस्य च तद्धितेनाति इत्यनेन अत्र यप्रत्ययः नाम तार्क्ष्य इत्यत्र यः यञ् अस्ति खलु अत्र तार्क्ष्य इत्यत्र यः य इति अस्ति तस्य लोपः भवति। न न न न न तथापि तथापि सन्देहः अस्ति एव मम। कः? यदि तस्य लोपः स्यात् तार्क्ष्य इत्यत्र यदि यकारस्य लोपः स्यात् तर्हि तार्क्ष्य इति प्रयोगे यकारः एव न श्रूयेत खलु। अतः अत्र तदेव अत्र अहं चिन्तयामि अत्र पाठभेदः अस्ति इत्येव मम अत्र निर्णयः अस्ति। अतः भवन्तः रामाश्रमीव्याख्यानस्य अथवा सुधाव्याख्यानस्य अस्य अन्यत्र पाठं पश्यन्ति चेत् एकवारं सूचयन्तु यत्र एतस्मात् किञ्चित् पाठः भिन्नः स्यात्। नाम तार्क्ष्यस्य इति न वक्तव्यं तार्क्ष इति नाम यत्र यकारः नास्ति तथा वक्तव्यम्। अथवा सुलभतया यत् पश्चात् उक्तवान् एव अस्ति विकल्पकोटौ यत् तृक्षस्य अपत्यम् इति अर्थे नाम गोत्रापत्यं तत्र तस्मिन् पक्षे तु क्लेशः एव नास्ति। अतः अत्र मम सन्देहः अस्ति। अतः अहम् अत्र इतोपि स्फुटतया वक्तुं शक्नुयाम् यदि मया इतोपि द्वित्राः पाठाः अवलोकिताः भवेयुः अस्याः व्याख्यायाः। अतः सद्यः यदि भवतां मनस्सु काचित् युक्तिः अस्ति तार्क्ष्यस्य अपत्यमिति अर्थे ऋष्यन्ते वृष्णिकुरुभ्यश्च इत्यनेन अण् प्रत्ययस्य साधना तर्हि भवन्तः कथयेयुः
माम् अपि बोधयेयुः परन्तु सद्यः एतामेव व्युत्पत्तिं गृह्णन्तु त्रिक्षस्य अपत्यम्। अस्तु अग्रे गच्छामः। वैनतेयः विनतायाः अपत्यं पश्यन्तु। विनता काचित् प्रसिद्धा अस्ति इतिहासे। गरुडः वैनतेयः इत्युच्यते। तर्हि विनता इति शब्दात् स्त्रीभ्यो ढक् अपत्यार्थे ढक् प्रत्ययः भवति। ढकः ढ अवशिष्यते। आयने ईनि ईयः फडखजगां प्रत्ययादीनाम् इत्यनेन सूत्रेण ढस्थाने ए आदेशः। किति च इत्यनेन आदिवृद्धिः भवति। वि इत्यत्र वकारोत्तरवर्ती यः ईकारः तस्य ऐ इति रूपेण वृद्धिः जायते। वैनता एय वैनतेया इति रूपं सिद्धं भवति। वि उपसर्गपूर्वक नम धातोः क्तप्रत्यये सति विनत टापि च विनता इति रूपं सिद्धं भवति। मकारस्य तु लोपः भवति अनुनासिकभूतस्य। ततः अग्रे किमस्ति? खगेश्वरः इति अस्ति। खगानाम् ईश्वरः षष्ठी तत्पुरुषसमासः अत्र वर्तते। सामान्यः खे गच्छति इति खगः। ख उपपदे सति गम धातोः डप् प्रत्ययः भवति। सप्तम्यां जनेरडः इत्यादीनि अनुशासनानि तत्र सन्ति एव। अतः ख गम ड तिलोपः ख ग खग। न श्रूयते। सम्यक् न श्रूयते। जी जी क्षणमेकं क्षणमेकम्। अधुना अधुना श्रूयते? अधुना तु श्रूयते, तस्मात् अनन्तरं न श्रूयते। कुत्र यावत् श्रुतमासीत् तद् वदन्तु। वैनतेयः इति वैनतेयस्तु गरुडे, तस्मात् किमिति किमिति? न खगः इति श्रुतं। खगः के गच्छति, के गच्छति। पूर्णिमा महोदय कथमस्ति? स्वास्थ्यं सम्यक् अस्ति? सम्यक् कदा कदा सम्यक् भवति, कदा कदा सम्यक् न अस्तु भवति। अस्तु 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 महोदय अस्तु धन्यवादः। हाँ अस्तु, तर्हि ख धन्यवादः महोदय, हाँ ख धन्यवादः। अस्तु अस्तु। ख गम ड ड एतस्य डकारस्य इति संज्ञा भवति। अवशिष्यते ख गम अ। पुनः टेः लोपः भवति। गम इत्यत्र अम् इति यः टि भागः अस्ति तस्य लोपः भवति। ख ग अ खग विभक्तिकार्ये कृते खगः इति रूपं सिद्धमस्ति। ईश्वरः इत्यत्र तु ईशधातोः एकं सूत्रमस्ति। स्थेषभासपि सकसो वरच् तेन वरच् प्रत्ययः भवति। ईश्वरा ईश्वरा इति रूपं सिद्धं भवति। अस्तु अग्रस्ति नागान्तकः इति तत्र पश्यन्तु। नागानाम् अन्तकः यत्र कुत्रापि नागं पश्यति सर्पं पश्यति तस्य अन्तमेव करोति स्वाहा। अतः षष्ठी तत्पुरुषः भवति। तत्र नागशब्दः तु अत्र नाम सप् वाचकः एव भवति। तत्र नगे भवः इति नागः। नगशब्द नाम पर्वतेषु नागाः भवन्ति। तर्हि नगशब्द यद्यपि अन्यत्रापि भवन्ति परन्तु विशेषेण पर्वतेषु भवन्ति। नगे भव नाम नगशब्दात् तत्र भव इत्यर्थे अणप्रत्ययः भवति। आदिवृद्ध्यादिकं कृत्वा नागशब्दः सिद्धः भवति। तस्यापि अन्ते गच्छामः चेत् नगशब्दः भवति। सः तु पर्वतार्थकः भवति। न गच्छति इति नगः नाम पर्वतः एकत्रैव तिष्ठति कुत्रापि न गच्छति। स्थिरः भवति अतः नगः भवति। नगे च यः भवति सः नागः भवति। अन्तकः इत्यत्र अन्तकः नाम यः अन्तं करोति। यमराजस्य एका आख्या भवति अथवा यः यस्य विनाशं करोति सः अन्तकः इति भवितुमर्हति। अत्र अन्तशब्दः एकः भवति। अन्तशब्दस्यापि अन्ते अन्तः यदा प्रविशामः तर्हि तत्रापि अति इति धातुः भवति अथवा अम् इति अपि एकः धातुः भवति। तस्मात् औणादिके तन् प्रत्यये कृते अपि न श्रूयते महोदय। अस्तु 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 प्रतीक्षे प्रतीक्षे। हाँ जी श्रूयते वा? हरिः ओम्। न श्रूयते। हाँ अधुना श्रूयते खलु? हाँ तर्हि अन्तं करोति इत्यर्थे अन्तशब्दः कथं सिद्ध्यति? अम् धातुः तस्मात् तन् प्रत्यये कृते अन्तशब्दः सिद्ध्यति। अन्तं करोति इत्यर्थे तत्र तत्करोति तदा चष्टे इत्यनेन सूत्रेण णिच् प्रत्ययः भवति। अन्त णिच् ततः प्रकृते अन्तकः इत्यत्र मूल् प्रत्ययः भवति। नाम णिजन्तात्
णुल् प्रत्ययः भवति। ततः णुलः वु अवशिष्यते। अन्त णिच् वु वु एतस्य अक इति अवशिष्यते। क्षन्तव्यं वु स्थाने अकादेशः भवति युवोरनाकौ। तर्हि अन्त न श्रूयते महोदय। न श्रूयते वा? क्षणमेकं, तर्हि अहं नेट्वर्क् चेञ्ज् करोमि वा? एर्टेल् योजयामि, अधुना जियो आसीत् एतावता। किञ्चित् वातायने च स्थापयामि। आं मान्य। अधुना का स्थितिः? श्रूयते वा? हरि ओम्। भग्नः जी, जायते। हरि ओम्। अधुना मान्यः? अधुना श्रूयते महोदय, परन्तु सम्यक् नास्ति। सम्यक् नास्ति इतोपि खलु? अन्तविषये किम् उक्तवान् आसीत् महोदय, तद् न श्रुतम्। अस्तु, पुनः वदामि। अधुना भवतां शब्दः श्रूयमाणः अस्ति, मम अम्यो श्रूयमाणः अस्ति? अरे, पुनः गतम्। भग्नः अस्ति परन्तु श्रूयमाणः अस्ति। अस्तु, तर्हि किञ्चित् किञ्चित् प्रयते वक्तुम्। हा, नागानाम् अन्तकः इति उक्तं खलु? तर्हि अन्तकः इत्यत्र नागशब्दस्य व्युत्पत्तिः तु उक्ता, सा तु बहुविश्रुता स्यादेव। अन्तं करोति इति अन्तकः। अन्तशब्दः अम् धातोः तन् प्रत्ययान्तः साधितः दृश्यते। ततः महोदय काचित् प्रविष्टवती। हा, ततः अन्तं करोति इत्यर्थे अन्तशब्दात् रणिच् प्रत्ययः भवति। तत्र सूत्रमेकं न भवति। श्रूयते महोदय। ओहो, न श्रूयते वा? तर्हि तु समस्या अस्ति। हरिः ओम्। क्षम्यतां महोदय। न श्रूयते खलु? अन्तशब्दस्य विषये किमपि न श्रुतम्। हा, तर्हि पुनः वदामि अन्तशब्दविषये। अधुना अन्तकः इति किमपि उक्तवान् आसीत्। आम्, सः तु लिङ्क् अन्तकः जातः गरुडः। अधुना किं वदन्ति, श्रूयते वा? बहु कष्टमस्ति चेत् तर्हि अग्रिमे पाठे पश्यामः, किं वदामः। नो चेत् अत्रैव स्थगयतु महोदय, अग्रिमवासरे करोतु। अद्य तर्हि अत्रैव स्थगयामः, किं वदन्ति, यदि सूत्रं न श्रूयते? एवं खलु? नागान्तकः इति अग्रिमवासरे। अस्तु, तर्हि नागान्तकः इत्यतः अग्रिमवासरे। आम् महोदय। आम् महोदय। पश्यामः, तर्हि अग्रिमवासरे पठिष्यामः। भवतु, मङ्गलं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्य अनघः गुणाः आम् महोदय, अग्रिमवासरे करोतु। क्षयो धीरा सश्रिये आम् आम् घृताय च। अस्तु, भवताम् अन्येषां प्रश्नानाम् अद्यतनपाठस्य च विषये अग्रिमवासरे वदिष्यामि। ग्रामे अस्मि, क्षन्तव्यः। शान्तिमन्त्रं महोदय। ग्रामे अस्मि, वृष्टिः महती